नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। माया कल्पित मातृता मुखमृषाद्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्ध विधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। प्रतिकर्म व्यवस्थोपपत्तिः इत्यस्मिन् प्रकरणे न्यायामृतकारैः कृतानामाक्षेपाणां समाधानम् अस्माभिः सिद्ध्यनुसारेण चिन्तनीयम् अस्ति। तत्र केषाञ्चित् प्रश्नानां समाधानं गते पाठे अस्माभिः दृष्टम्। अद्य इतोपि केचन प्रश्नाः न्यायामृतकारैः अस्माकं प्रक्रियायां कृताः सन्ति। तेषां प्रश्नानां कीदृशम् उत्तरं वक्तव्यम् इति किञ्चित् चिन्तयामः। अद्य अस्माकं विचारः कुत्र आरभ्यते इत्युक्ते ननु एकाज्ञानपक्षे रूप्यादेः शुक्तिज्ञानेन स्वकारणे प्रविलयमात्रं क्रियते मुद्गरप्रहारेण इव घटस्य न तु अज्ञानं निवर्त्यते इति ते मतं न युक्तम्। न्यायामृतकाराः प्रथमतः अद्वैतिनां मतस्य अनुवादं कुर्वन्ति। अनुवादं कृत्वा इदं यत् तव मतं वर्तते तत् अयुक्तं वर्तते इति प्रतिपादयितुम् इच्छन्ति। इदं मतम् अस्माभिः ज्ञायते एव एकाज्ञानपक्षे का स्थितिः इत्युक्ते रूप्यस्य शुक्तिज्ञानेन बाधः भवति इति वक्तुं न शक्यते। प्रक्रियां स्मरन्तु। कार्यनाशो हि द्विविधः, कश्चिदुपादानेन सह कश्चित् उपादानेन विना। उपादानेन सह यः नाशः सः बाधः इति उच्यते। उपादानेन विना यः नाशः सः निवृत्तिः इति उच्यते। इयं प्रक्रिया परिभाषायाम् अस्माभिः दृष्टा वर्तते। तदनुसारेण अयम् एकः प्रश्नः क्रियते। एकाज्ञानपक्षे रूप्यादेः शुक्तिज्ञानेन बाधः इति वक्तुं न शक्यते। कुतः शुक्तिज्ञानेन रूप्यस्य बाधः क्रियते इत्यस्य कः अर्थः स्यात्? रूप्यस्य यद् उपादानं तदपि निवर्तते इति अर्थो वक्तव्यः। किन्तु एकाज्ञानपक्षे
शुक्तिज्ञानेन अज्ञानस्य निवृत्तिः क्रियते चेत् सद्यो मोक्षापत्तिः इति पूर्वं पृष्टमस्ति। अतः एकाज्ञानपक्षे अवश्यं वेदान्तिना इदमेव वक्तव्यं, शुक्तिज्ञानेन रजतस्य निवृत्तिमात्रं क्रियते, बाधः न क्रियते, प्रविलयमात्रं क्रियते, स्वरूपेण नाशो भवति, कारणात्मना तु अवस्थानम् अनुवर्तते। यथा मुद्गरप्रहारेण घटस्य नाशः क्रियते, घटस्तु मृद्रूपेण कारणात्मना अनुवर्तते, तदेव प्रकृतेऽपि एकाज्ञानपक्षं स्वीकृत्य यदा चिन्तनं क्रियते तदानीं शुक्तिज्ञानेन रूप्यस्य निवृत्तिमात्रं क्रियते, न तु बाधः क्रियते इति तव मतं वर्तते इति प्रथमतः अनुवादः। इदं यत् तव मतं तत् अयुक्तम् इति न्यायामृतकारैः उच्यते। पश्यन्तु, अनुवादं पठामि। ननु एकाज्ञानपक्षे रूप्यादेः शुक्तिज्ञानेन स्वकारणे प्रविलयमात्रं क्रियते, बाधो न क्रियते इत्याशयः, निवृत्तिमात्रं क्रियते, स्वरूपेण नष्टं चेदपि कारणात्मना अनुवर्तते। यतो हि एकाज्ञानपक्षः शुक्तिज्ञानेन तदपि अज्ञानं निवृत्तम् इत्युक्ते मोक्षस्यात्, अतः अज्ञानं न निवर्तते। तर्हि रूप्यस्य किं भवति? रूप्यस्य तु स्वरूपेण निवृत्तिमात्रं भवति। किमिव? मुद्गरप्रहारेण घटस्य इव। मुद्गरप्रहारेण घटस्य यथा निवृत्तिमात्रं क्रियते तद्वत् प्रकृतेऽपि अज्ञानस्य निवृत्तिर्नास्ति, उपादानेन सह कार्यनाशो नास्ति, किन्तु उपादानेन विना कार्यनाशः अस्ति। उपादानम् अज्ञानं न निवर्त्यते शुक्तिज्ञानेन इति यत् तव मतम्। एतावत्पर्यन्तम् अस्माकं मतस्य अनुवादः। इदम् अयुक्तम् इति न्यायामृतकाराः वदन्ति। कुतः इत्युक्ते तैः एका व्याप्तिरानीता। का व्याप्तिः इत्युक्ते ज्ञानम् अज्ञानस्यैव निवर्तकम् इति एका व्याप्तिः वर्तते। ज्ञानम् अज्ञानस्यैव निवर्तकम्, अज्ञाननिवृत्तिद्वारा एव अज्ञानकार्यस्यापि निवर्तकम् इति व्याप्तिर्वर्तते। प्रकृते भवता किमुच्यते? ज्ञानेन रूप्यं निवर्तते, रूप्यस्य उपादानम् अज्ञानं तु न निवर्तते इति कथं वक्तुं शक्यते? ज्ञानम् अज्ञानस्यैव निवर्तकम् इति व्याप्तिर्वर्तते। तर्हि ज्ञानस्य अज्ञाननिवृत्तिद्वारा एव रूप्यनिवर्तकत्वं वक्तव्यं। तर्हि रूप्यं स्वरूपेण नश्यति, कारणात्मना अनुवर्तते, तत्र अज्ञानस्य नाशो नास्ति इति यत् तव मतं तत् अयुक्तम् इति अभिप्रायः अस्ति न्यायामृतकाराणां। पश्यन्तु, यतो हि ज्ञानम् अज्ञानस्यैव निवर्तकम् इति व्याप्तिबलात् ज्ञानस्य अज्ञाननिवृत्तिद्वारा एव अन्यविरोधित्वेन अज्ञानम् अनिवर्त्य रूप्यादिनिवर्तकत्व अयोगात् ज्ञानस्य रूप्यादिनिवर्तकत्वं न युज्यते। कुतः? ज्ञानम् अज्ञानस्यैव निवर्तकम् इति व्याप्तिर्वर्तते। तर्हि ज्ञानेन रूप्यस्य निवृत्तिः कर्तव्या चेदेकः मार्गः अस्ति। ज्ञानेन अज्ञाननिवृत्तिद्वारा अज्ञानकार्यस्य निवृत्तिः कर्तुं शक्यते। अज्ञानम् अनिवर्त्य अज्ञानकार्यस्य रूप्यस्य निवृत्तिः कर्तुं न शक्यते। अतः तव मतम् अयुक्तम् इति उच्यते। यतः ज्ञानम् अज्ञानस्यैव निवर्तकम् इति व्याप्तिबलात् ज्ञानस्य अज्ञाननिवृत्तिद्वारा एव अन्यविरोधित्वेन अज्ञानम् अनिवर्त्य अज्ञानम् अनिवर्त्य रूप्यादिनिवर्तकत्व अयोगात् इति एको दोषः। द्वितीयः दोषः कः इत्युक्ते अत्र मम पुस्तके पङ्क्तौ शोधनम् अस्ति। अहं यथा पङ्क्तिं पठामि तथैव पङ्क्तिः अस्ति न वा इति पश्यन्तु। शुक्तिज्ञानेन अज्ञान अनिवृत्तौ इति भवेत्। मम पुस्तके अज्ञाननिवृत्तौ इत्येव अस्ति, साक्षात् विपरीतः अर्थः भविष्यति। अज्ञान अनिवृत्तौ
इति तत्र पाठशोधनं कर्तव्यं। यदि सम्यक् अस्ति तर्हि क्लेशो नास्ति, यदि सम्यक् नास्ति तर्हि शोधयन्तु। शुक्तिज्ञानेन अज्ञान अनिवृत्तौ अभिव्यक्त चैतन्य संबंध अभावेन भ्रांताविव बाधे अपि शुक्तेः अप्रकाशापत्तेः। किम आपाद्यते पूर्वपक्षिणा? बाधकालेऽपि शुक्तिः न प्रकाशेत, यतो हि आवरणं तथैव अस्ति। शुक्तिज्ञानेन अज्ञानस्य निवृत्तिस्तु नैव कृता, रूप्यस्य स्वरूपेण निवृत्तिः कृता, अज्ञानं तु तथैव तिष्ठति। तर्हि किम् अभिव्यक्त चैतन्य संबंधः शुक्तेः नैव आगतः, तच्चैतन्यम् इदानीमपि अज्ञान आवृतम् एव वर्तते। तर्हि बाधकालेऽपि शुक्तेः प्रकाशः नैव स्यात्, यतो हि शुक्त्यवच्छिन्न चैतन्यस्य अज्ञानेन आवृतत्वम् इदानीमपि वर्तते। यतो हि त्वया एव उक्तं तादृशस्थले शुक्तिज्ञानेन अज्ञानस्य निवृत्तिर्न क्रियते, किन्तु रूप्यस्य स्वरूपेण नाशमात्रं क्रियते। तर्हि बाधकालेऽपि शुक्तेः प्रकाशो न स्यात्, तथा च अनुभवविरोधः इति आपादयितुः आशयः वर्तते। पश्यन्तु, शुक्तिज्ञानेन अज्ञान अनिवृत्तौ, शुक्तिज्ञानेन अज्ञानस्य निवृत्तिर्न क्रियते चेत् शुक्तिज्ञानेन अज्ञान अनिवृत्तौ अभिव्यक्त चैतन्य संबंधाभावेन शुक्त्या सह अभिव्यक्त चैतन्य संबंधो न जातः इति कृत्वा भ्रान्तौ यथा शुक्तेः भानं नास्ति तद्वत् बाधकालेऽपि शुक्तेः भानं न स्यात् इति आपादनम्। शुक्तिज्ञानेन अज्ञान अनिवृत्तौ अभिव्यक्त चैतन्य संबंधाभावेन भ्रान्तौ इव बाधे अपि शुक्तेः अप्रकाशापत्तेश्च इति चेत् न। एतावत्पर्यन्तं प्रश्नः। तव मतम् अयुक्तं, तत्र इदं कारणद्वयं पूर्वपक्षिणा प्रदर्शितं। तत्र समाधानम् उच्यते। आदौ अर्धाङ्गीकारः, सा व्याप्तिः समीचीना एव, ज्ञानम् अज्ञानस्यैव निवर्तकम् इति व्याप्तिः समीचीना, किन्तु ज्ञानम् अज्ञानस्यैव निवर्तकम् इत्यत्र निवृत्तिः किं रूपा इत्युक्ते उच्छेदरूपा निवृत्तिः विवक्षिता वर्तते। ज्ञानम् अज्ञानस्य निवर्तकम् इति यदा उच्यते तदानीम् अज्ञानस्य बाधकम् इति आशयो वर्तते। यतो हि पश्यन्तु, बहूनि स्थलानि सन्ति, अस्माभिः तानि स्थलानि दृष्टानि अपि सन्ति। ज्ञानेन उत्तरज्ञानेन पूर्वज्ञानस्य नाशः क्रियते, तर्हि तादृशस्थले अज्ञानस्यैव निवर्तकमिति वक्तुं शक्यते वा? न, अज्ञानस्यैव निवर्तकमिति तत्र निवृत्तिपदेन किं स्वीकर्तव्यं? बाधरूपं, बाधरूपा निवृत्तिरेव तत्र विवक्षिता अस्ति। इयं व्याप्तिः समीचीना, किन्तु इयं व्याप्तिः उच्छेदविषयिणी। उच्छेदः नाम त्रैकालिकनिषेधः, न तु स्वरूपेण नाशमात्रम्। उपादानेन सह कार्यनिवृत्तिः विवक्षिता यदा, तदानीमेव इयं व्याप्तिः सम्यक् सङ्गच्छति। यतः इति चेत् न, यतः ज्ञानम् अज्ञाननिवर्तकम् इति व्याप्तेः उच्छेद विषयत्वात्। उच्छेदो नाम उपादानेन सह कार्यस्य निवृत्तिः। अन्यत् पदं तु अस्माकं प्रसिद्धमेव, बाधः। तर्हि ज्ञानम् अज्ञानस्य बाधकम् इति उच्यते चेत् इतोपि स्पष्टं भवति। निवर्तकम् इत्युक्ते नाशमात्रं क्रियते चेदपि लोके इत्युक्ते शास्त्रे अपि निवर्तकम् इत्यस्य तादृशः अर्थः स्वीकर्तुं शक्येत। अत एव अस्माभिः तत्र स्पष्टतया वक्तव्यम्, अत्र निवृत्तिः उच्छेदरूपा विवक्षिता अस्ति। स्वकारणे सूक्ष्मरूपेण अवस्थाने तदनङ्गीकारात्। इदानीम् उपादानकारणस्य नाशो न जातः, स्वरूपेण नष्टं, कारणात्मना अनुवर्तते, तादृशस्थले एतादृशी व्याप्तिः नाङ्गीक्रियते अस्माभिः। तादृशस्थले उच्छेदो भवति, ज्ञानेन उच्छेदो भवति इति नाङ्गीक्रियते। अतः बहूनि स्थलानि ज्ञाननिवर्त्यत्वान्यथानुपपत्तिप्रकरणे न्यायामृतकारैः प्रदर्शितानि एव। ज्ञानं कस्यचित् नाशकं भवति, इदानीं निवर्तकं भवति इति न वक्तव्यं, निवर्तकम् इत्यस्य उच्छेदकम् इति खलु अर्थः। तर्हि ज्ञानेन स्वप्रागभावो निवर्तते वा, विषं निवर्तते वा, तत्र सेतुदर्शनेन पापं निवर्तते वा इति स्थलानि सन्ति खलु। तत्र सर्वत्रापि स्वरूपेणैव नाशः, कारणात्मना तु अनुवर्तते। तत्र सा व्याप्तिः न योजनीया वर्तते। इदमेकं समाधानं प्रक्रियान्तरं स्वीकृत्य अपरमपि समाधानं दातुं शक्यते।
इतः परं यद्वाक्यमस्ति तद् अन्यां प्रक्रियां स्वीकृत्य उत्तरम् उच्यते। शुक्तिज्ञानस्य च अनवच्छिन्न चैतन्य आवरण रूप मूलाज्ञान अनिवर्तकत्वे अपि अवच्छिन्न चैतन्य आवरण रूप तूलाज्ञान निवर्तकत्वेन अभिव्यक्त चैतन्य संबंधात् बाधदशायां रूप्य निवृत्ति शुक्ति प्रकाशयोः अपि उपपत्तेः। किमर्थं प्रक्रियान्तरमिति मया उच्यते इत्युक्ते उक्तिरूप्यं तूलाज्ञानस्यैव कार्यम् इति स्वीकृत्य द्वयोः प्रश्नयोः सम्यक् एव समाधानं कर्तुं शक्यते। शुक्तिज्ञानेन मूलाज्ञानस्य निवृत्तिर्नास्ति चेदपि तूलाज्ञानस्य निवृत्तिस्तु भवति। तर्हि तूलाज्ञानं निवृत्तम् इति कृत्वा रूप्यस्य बाधः अपि उपपद्यते, शुक्तेः प्रकाशः अपि उपपद्यते। शुक्तेः प्रकाशो न स्यात् इति तेन आक्षिप्तमासीत्। किमर्थमित्युक्ते शुक्तिज्ञानेन अज्ञानं तु न निवृत्तम्, अज्ञानकार्यस्य स्वरूपेण नाशमात्रं कृतम्। अज्ञानम् अनुवर्तते चेत् अभिव्यक्त चैतन्य संबंधो न भवति, अतः शुक्तेः प्रकाशो न स्यात् इति उच्यते। किन्तु प्रक्रियान्तरं यदा अस्माभिः स्वीक्रियते तदानीं तूलाज्ञानमेव रूप्यस्य उपादानं, तच्च तूलाज्ञानं शुक्तिज्ञानेन निवर्तते एव। अतः अभिव्यक्त चैतन्य संबंधः शुक्तेः अपि लभ्यते। अतः बाधकाले शुक्तेः प्रकाशः अपि उपपादयितुं शक्यते, रूप्यस्य बाधितत्वम् अपि उपपादयितुं शक्यते इति आशयः। शुक्तिज्ञानस्य मूलाज्ञान अनिवर्तकत्वे अपि तूलाज्ञान निवर्तकत्वम् अस्ति इति प्रक्रियान्तरं स्वीकृत्य इदं समाधानं। तदेव मूलाज्ञानम् इत्युक्ते किम् इति किञ्चित् वर्णितम्। अनवच्छिन्न चैतन्यावारकम् इति तस्य एकं विशेषणं। तूलाज्ञानं नाम अवच्छिन्न चैतन्यावारकम् इति। अर्थस्तु स एव। शुक्तिज्ञानेन मूलाज्ञानस्य निवृत्तिर्न क्रियते चेदपि तूलाज्ञानस्य तु निवृत्तिः क्रियते खलु, तर्हि क्लेशो नास्ति इति। तत्र विशेषणं सम्यक् स्मरन्तु। मन्दं मन्दं पठामि समन्वयो भवति, क्लेशो नास्ति। शुक्तिज्ञानस्य च अनवच्छिन्न चैतन्य आवरण रूप मूलाज्ञान अनिवर्तकत्वे अपि। अनवच्छिन्नं यत् चैतन्यं शुद्ध चैतन्यं, तदावारकं यदज्ञानम् इत्युक्ते मूलाज्ञानं, तस्य निवृत्तिं न करोति चेदपि, शुक्तिज्ञानेन तादृशस्य मूलाज्ञानस्य निवृत्तिः न जायते चेदपि अवच्छिन्न चैतन्यम् इत्युक्ते प्रकृते शुक्त्यवच्छिन्न चैतन्यम्, अवच्छिन्न चैतन्यावरण रूप तूलाज्ञान निवर्तकत्वेन अभिव्यक्त चैतन्य संबंधः शुक्तेः लभ्यते। अभिव्यक्त चैतन्य संबंधात् बाधदशायां रूप्य निवृत्ति, अत्र निवृत्तिपदेन उच्छेद रूपा निवृत्तिर्विवक्षिता, रूप्य निवृत्ति शुक्ति प्रकाशयोः अपि उपपत्ते इदं जातम्। इतः परं प्रकारान्तरेण अन्यः एकः प्रश्नः। कः प्रश्नः इत्युक्ते उपादेयं यद्वर्तते तेन उपादेयेन उपादानस्य अभिभवः कुत्रापि दृष्टो वा? उपादेयेन उपादानस्य अभिभवः कुत्रापि न लक्षितः किल, तर्हि कथम्? आचार्य प्रथमायां पंक्तौ यतो ज्ञानम् अज्ञानं निवर्तकम् इति व्याप्ते उच्छेद विषयत्वात् स्वकारेण सूक्ष्म रूप अवस्थाने तद् अनंगीकारात्। अयं तु इदं तु एक ज्ञानपक्षं न? एवम् एवं। तो अस्मिन् पक्षे शुक्तेः अप्रकाश अस्याः शङ्कायाः तदेव तस्याः शङ्कायाः वारणं कर्तुं न शक्यते इति कृत्वा प्रक्रियान्तरम् आश्रीयते। एक अज्ञान पक्षे अस्याः शङ्कायाः समाधानमस्ति, अद्यैव अग्रे आगच्छति। नाम अद्य आगच्छति वा न वा इति अहं न नाम अग्रे अस्ति अयं विचारः, अद्य आगच्छति वा न वा इति मम डौट् अस्ति। किन्तु अयं प्रश्नः अस्ति, एकाज्ञानपक्षे कथं व्यवस्था? बहूनि उदाहरणानि सन्ति। अहं किञ्चित् पुटद्वयं भवन्तः अग्रे पश्यन्ति चेत् पङ्क्तिमपि वक्तुं शक्नोमि अधुनैव। शक्त्यभिभवाद्वा तूलाज्ञाननाशाद्वा अवस्थाविशेषप्रत्यवाद्वा एकदेशनाशाद्वा भीरुभटवदपसरणाद्वा कटवत् संवेष्टनाद्वा इति एका पङ्क्तिरस्ति। तस्यां पङ्क्तौ अस्य प्रश्नस्य उत्तरं लभ्यते। इत्युक्ते एकाज्ञानम् इति एकाज्ञानोपादानकत्वं रूप्यस्य स्वीक्रियते चेदपि कथं समाधानम् इत्युक्ते
तत्र समाधानम् आगच्छति। इदानीं तु प्रक्रिया किम् अस्ति इत्युक्ते अस्मिन् प्रकरणे न्यायामृतकारैः एकाम् एव प्रक्रियामादाय दूषणं न कृतं। तैः शाखाचङ्क्रमणवत् सर्वत्र प्रश्नः कृतः अस्ति। तर्हि यत्र यां प्रक्रियाम् आश्रित्य उत्तरं दातुं शक्यते तत्र तां प्रक्रियाम् आश्रित्य उत्तरम् उक्तमस्ति इति विशेषः। वस्तुतः एका एव प्रक्रिया चेत् सम्यक् भवति, किन्तु तैः सर्वासु प्रक्रियासु सञ्चारं कृत्वा प्रश्नः क्रियते इति कृत्वा अस्माभिरपि सर्वासु प्रक्रियासु सञ्चारं कृत्वा उत्तरं दातुं शक्यते। जल्पकथायाम् अयं दोषो नास्ति। स्वकीयगोष्ठ्यां तु अवश्यं सम्यक् उत्तरं वक्तव्यम्, अस्मिन् पक्षे अस्य अस्य प्रश्नस्य कथं समाधानम् इति। अतः मया उच्यते न्यायामृते येन क्रमेण प्रश्नाः तेन क्रमेण उत्तरम् इति। सङ्गतिः अपि सिद्धिकारैर्योजनीया खलु। तुला अज्ञान मूला अज्ञानयोः मध्ये कोऽपि सम्बन्धः वर्तते वा? सम्बन्धः अस्ति। अवस्था अवस्थावद् भावः, किन्तु अवस्था अज्ञान तदेव। अवस्था अज्ञान तुला अज्ञान भिन्न वस्तु। न न न नाम समानमेव, पदभेदः। पदं केवलं भिद्यते। केषुचित् पुस्तकेषु तुला नाम कैश्चित् प्राचीनाचार्यैः इदं पदं प्रयुक्तं, कैश्चित् आचार्यैः अवस्थाज्ञानमिति पदं प्रयुक्तं। अयमपि विचारः अत्र अस्ति अग्रे। अवस्था अवस्थावतोः भेदः अस्ति वा अभेदः अस्ति वा इति विचारः अस्ति, अत्रैव अग्रे अस्ति। अद्य आगच्छति न वा इति मम संशयः अस्ति केवलम्। एवम्। इदानीम् अग्रिमः प्रश्नः कः इत्युक्ते उपादेयेन उपादानस्य अभिभवः क्रियते इति दृष्टं वा? इदानीम् उपादानं तु अज्ञानम्, उपादेयं वृत्तिरूपं ज्ञानं। तर्हि उपादेयेन उपादानस्य अभिभवः क्रियते इति त्वया उक्तम्। आवरणस्य अभिभवः क्रियते वृत्त्या इति, तद् उचितं वा? कुत्रापि दृष्टं वा इत्युक्ते दृष्टम् इत्येव उत्तरम्। उपादेयेनापि उपादानस्य अभिभवो भवति इति दृष्टं। कुत्र दृष्टम् इत्युक्ते वृश्चिकशरीरस्य उपादानं गोमयम्, वृश्चिकशरीरस्य उपादानं गोमयम्। किन्तु वृश्चिकशरीरं दृष्ट्वा इदं गोमयम् इति प्रतीयते वा? न प्रतीयते। तर्हि गोमयस्य अभिभवो जातः। एवमेव वृक्षस्य उपादानं मृत्, किन्तु वृक्षं दृष्ट्वा इयं मृत् इति प्रतीयते वा? न प्रतीयते। तर्हि कुत्रचित् उपादेयेनापि उपादानस्य अभिभवः दृष्टो वर्तते इति उच्यते। न च उपादेयभूतया वृत्त्या उपादानभूत अविद्याभिभवः न घटते। उपादेयेन उपादान अभिभव अदर्शनात् इति प्रश्नः। कुत्रापि उपादेयेन उपादानस्य अभिभवो भवति इति न दृष्टं। तर्हि भवता कथं वक्तुं शक्यते वृत्त्या अज्ञानस्य अभिभवः क्रियते इति? वृत्तिस्तु उपादेया, अज्ञानं तु उपादानं। तर्हि वृत्त्या अज्ञानस्य अभिभवः भवति इति कथं वक्तुं शक्यते इति प्रश्नकर्तुः आशयः। समाधानं किम् इति न च वाच्यम्। वृश्चिकादिना गोमयादेः उपादानस्यापि अभिभवदर्शनात्। वृश्चिकादिना इत्युक्ते वृश्चिकशरीरं स्वीकर्तव्यं। वृश्चिकशरीरस्य गोमयम् उपादानं, किन्तु वृश्चिकं दृष्ट्वा इदं गोमयम् इति न प्रतीयते। तर्हि उपादानस्य अभिभवः तादृशस्थले अस्ति। एवमेव आदिपदेन इदं स्वीकर्तुं शक्यते। मृदुपादानकः वृक्षः, किन्तु काष्ठं मृत् इति नैव प्रतीयते। तर्हि तत्रापि उपादानस्य अभिभवो जातः। किञ्च इयं प्रक्रिया परिणामवादम् अभ्युपगत्य एव योजयितुं शक्यते। आरम्भवादः अभ्युपगम्यते चेत् तत्र गोमय परमाणवः उपादानम् इत्यादि न प्रष्टव्यम् अत्र इति अग्रिमपङ्क्तौ उच्यते। आरम्भवाद अनभ्युपगमाच्च न गोमय अवयवानाम् उपादानत्वशङ्का। गोमय अवयवाः एव उपादानम् इत्यादिकं सर्वं न प्रष्टव्यम्, अस्माभिः तु परिणामवादः एव स्वीक्रियते इति कश्चित् शङ्काविशेषः, अवान्तरशङ्काविशेषः जातः। इतः परम् अग्रिमा शङ्का। आवरण अभिभवः
वृत्त्या जायते उत वृत्ति प्रतिबिंबित चैतन्येन जायते। चैतन्येन इति, किन्तु व्यवहारस्तु वृत्त्या जायते इत्येव खलु। वृत्तिप्रतिबिम्बितचैतन्यम् अपेक्षितम्। इदानीं केवलया वृत्त्या न कर्तुं शक्यते, वृत्तेः जडत्वात्। तत्तु अस्माभिः स्वप्रक्रिया उपपादनावसरे एव उक्तं। केवल अग्नि अदाह्यस्यापि इन्धन समारूढ अग्निदाह्यत्ववत् इति उक्तं किल। तर्हि तत्रापि वृत्तिः आवरणस्य अभिभवं करोति इति न आशयः, वृत्त्यवच्छिन्नं चैतन्यमेव इत्येव तत्रापि अभिप्रायः। किन्तु सर्वत्र यदा वृत्त्या क्रियते इति उच्यते तद् किमुच्यते, अंडर्स्टूड् इति। वृत्त्यवच्छिन्न चैतन्येन इति तद् अभ्युपगम्यैव सर्वोऽपि व्यवहारः अस्ति इत्युक्ते गौणप्रयोगः। इतः परं प्रकारान्तरेण शङ्का। का शङ्का इत्युक्ते पुनरपि पूर्वं या रीतिः अनुसृता तां रीतिम् अनुसृत्यैव प्रथमतः अद्वैतमतस्य अनुवादः, पश्चात् इदं यत् तव मतं तन्न युक्तम् इति। किमित्युक्ते चक्षुरादिजन्या काचित् वृत्तिर्वर्तते, शुक्तिवृत्तिः। चक्षुरादिजन्या शुक्तिवृत्तिः वर्तते। तया मूलाज्ञानस्य अभिभवः न क्रियते चेदपि तूलाज्ञानस्य अभिभवः तु क्रियते इति त्वया उक्तं किल। इदं तव मतम् अनुचितम् इति पूर्वपक्षिणाम् अभिप्रायः अस्ति। चक्षुरादिजन्यवृत्त्या मूलाज्ञानस्य अभिभवो न भवति, किन्तु तूलाज्ञानस्य अभिभवो भवति इति यत् त्वया उक्तम् इदं न युज्यते इति पूर्वपक्षः अस्ति। अहं सरलया भाषया उक्तवान्, इदानीं ग्रन्थकाराणां भाषाम् उपजीव्य इममेव प्रश्नं पुनः उपपादयामः। ननु चक्षुरादिजन्य शुक्त्यादिवृत्तेः सप्रकारिकायाः निष्प्रकारक शुद्ध चैतन्य अविषयकतया तदावरण रूप मूलाज्ञान अभिभव अभावे अपि अवच्छिन्न विषयया अवच्छिन्न चैतन्य आवरण रूप तूलाज्ञान अभिभवः युज्यते इति ते मतम् अयुक्तम्। सरलः एव विचारः। मूलाज्ञानस्य निवृत्तिर्न अभिभवः न क्रियते चेदपि तूलाज्ञानस्य तु अभिभवः क्रियते खलु इति यत् त्वया उक्तं तदनुचितम् इति। कुतः इति विस्तरेण उपपादयन्ति ते। पश्यन्तु, तत्र कारणं वदन्ति। तूलाज्ञानं कस्य आवरणं करोति? अवच्छिन्न चैतन्यस्य आवरणं करोति इति खलु तव अभिप्रायः। तूलाज्ञानम् इत्युक्ते शुक्त्यवच्छिन्न चैतन्य आवारकम् अज्ञानमेव तूलाज्ञानम् इत्युच्यते। तर्हि तूलाज्ञानेन अवच्छिन्न चैतन्यस्य आवरणं क्रियते इति तव अभिप्रायो वर्तते। किन्तु अवच्छिन्नं चैतन्यं तु अविद्याकल्पितं किल। अवच्छिन्नं चैतन्यम् अविद्याकल्पितम्। अविद्याकल्पितत्वादेव तस्य जडत्वं मिथ्यात्वं च वर्तते। तर्हि जडत्वं वर्तते चेत् तस्य प्रकाशः प्रसक्तः एव नास्ति। पूर्वोक्तरीत्या जडे आवरण कृत्यं नास्ति इति कृत्वा चैतन्ये एव आवरणं कल्पनीयम् इति बहुधा वेदान्तिना उक्तमस्ति। जडस्य आवरणं कृत्वा किं प्रयोजनं? प्रसक्त प्रकाशस्य आवरणं विना यस्य प्रकाशः प्रसज्यते तस्य खलु आवरणं कर्तव्यम्। अतः जडस्य आवरणं नास्ति, चैतन्यस्यैव आवरणम् इति वेदान्तिना उक्तमस्ति। किन्तु प्रकृते किं जातम्? अवच्छिन्नं चैतन्यं यत्त्वया उच्यते तस्य अवच्छिन्न चैतन्यस्य अविद्याकल्पितत्वं वर्तते। तर्हि अविद्याकल्पितत्वादेव तस्य जडत्वं वर्तते। जडत्वादेव तस्य प्रकाशः न प्रसज्यते। तर्हि अप्रसक्तप्रकाशे आवरणं किमर्थं कल्पनीयमस्ति? प्रसक्तप्रकाशे खलु आवरणं कल्पनीयं। किन्तु अप्रसक्तप्रकाशे त्वया आवरणं कल्पितमस्ति। मूलाज्ञानस्थले मूलाज्ञानरूपम् आवरणं तु निरवच्छिन्न चैतन्यस्य आवरणं करोति, तत्र सम्यक्। किन्तु प्रकृते तु न सम्यक् खलु, यतोहि त्वयापि इदं नाभ्युपगतं वर्तते। आवरणं तु प्रसक्तप्रकाशस्यैव इति एव तव मतम्। इदानीम् अनवच्छिन्न चैतन्यस्य मूलाज्ञानेन आवृतत्वम् इत्युक्ते सम्यक्, किन्तु अवच्छिन्नं चैतन्यं तूलाज्ञानेन आवृतं वर्तते इत्युक्ते तव मतहानिः खलु। त्वया यदुक्तं तद्विपरीतमेव जातमिदम् इति कारणं वदन्ति। पश्यन्तु, अवच्छिन्ने अविद्याकल्पिते अप्रसक्तप्रकाशे मूलाविद्या
मूलाविद्यायाः इव तदावरणशक्तेः अयोगात् मूलाविद्यायाः आवरणम् अस्ति किन्तु तद् निरवच्छिन्नचैतन्यस्य आवरणं तत् किन्तु तत्स्थले तु निरवच्छिन्नचैतन्यस्य आवरणं कर्तुं शक्नोति मूलाविद्या प्रकृते तूलाविद्या तद् न कर्तुं शक्नोति यतोहि इदं तु कल्पितं जडं वर्तते अप्रसक्तप्रकाशं पश्यन्तु सर्वम् अपि विशेषणं हेतुगर्भविशेषणं यतः अवच्छिन्नम् अतः अविद्या कल्पितं यतः अविद्या कल्पितम् अत एव तस्य जडत्वं यतः जडत्वम् अत एव अप्रसक्तप्रकाशं तर्हि तादृशस्य अप्रसक्तप्रकाशस्य आवरणशक्तिः किमर्थं तत्र आवरणं क्रियते इति किमर्थं वक्तव्यं त्वया तन्नाभ्युपगम्यते किल त्वया अनभ्युपगमाच्च तर्हि अस्तु स एव एकां रीतिं वदति तत्रापि उपपादयितुं शक्यते वा इति जडविशिष्टमात्मानम् आवृणोति अज्ञानमिति भवतु अज्ञानं तूलाज्ञानं जडविशिष्टमात्मानम् आवृणोति इति कथम् इत्युक्ते एवम् उच्यते चेदपि कः क्लेशः जडं तु अनावृतमेव तिष्ठति यतोहि जडे आवरणं कल्पयित्वा प्रयोजनं नास्ति तर्हि जडं तु अनावृतमेव तत्र विशेष्यांशः आत्मा तत्र आवरणं स्वीक्रियताम् आवृतम् आत्मा तु आवृतः तर्हि जडविशिष्टम् आत्मानम् आवृणोति इति वक्तुं शक्यते यद्यपि जडे आवरणं नास्ति विशेष्यांशे आत्मनि एव आवरणमस्ति तथापि जडविशिष्टम् आत्मानम् आवृणोति इदम् अज्ञानम् इदं स्वीक्रियते चेदपि इदम् अज्ञानं कीदृशमस्ति इति पश्यन्तु विशेषण अनावारकं विशेष्यमात्र आवारकं च वर्तते यत् अज्ञानं जडविशिष्टमात्मानम् आवृणोति इति त्वया उच्यते तद् अज्ञानं कीदृशं विशेषणस्य आवरणं न करोति विशेष्यस्य आवरणं करोति तर्हि विशेषण अनावारकं विशेष्य आवारकम् एतादृशम् अज्ञानमस्ति अस्तु तेन किं फलितं विशेष्यांशे एव आवरणमस्ति इति फलितं तर्हि विशेष्यांश आवरण निवृत्तिं विना विषयस्य प्रकाशः न उपपद्यते इति वक्तव्यं तर्हि इदानीं शुक्तिज्ञानेन आवरणभङ्गः कर्तव्यः इत्युक्ते विशेष्यनिष्ठस्य आवरणस्य भङ्गः कर्तव्यः तर्हि विशेष्यांश आवरणं निवर्तते इत्युक्ते पुनः मोक्षापत्तिरेव इदानीम् अज्ञानं नास्ति एव जडे अज्ञानेन आवरणं नैव कर्तव्यम् अपेक्षा नास्ति तर्हि अज्ञानेन किम् आवृतं वर्तते विशेष्यांशः आवृतः वर्तते तर्हि यावत्पर्यन्तं तदावरणभङ्गो नास्ति तावत्पर्यन्तं विषयप्रकाशो नास्ति तदावरणं भग्नं चेत् इतः परं किम् अवशिष्टं सद्यो मोक्षः स्यात् इति आपत्तिः वर्तते तदर्थं समीचीना एका पङ्क्तिः नाम क्लिष्टा पङ्क्तिः वर्तते अहं विषयमुक्तवान् पङ्क्तितः सः अर्थः अस्माभिः प्राप्तव्यः वर्तते अवच्छिन्ने अविद्याकल्पिते अप्रसक्तप्रकाशे मूलाविद्यायाः इव तदावरणशक्तेः अयोगात् मूलाविद्यायाः इव इति व्यतिरेकदृष्टान्तः मूलाविद्यास्थले क्लेशो नास्ति तूलाविद्यया तस्य आवरणं क्रियते इत्युक्ते क्लेशः त्वया अनभ्युपगतत्वाच्च अस्तु जडविशिष्टात्मानं प्रति तदभ्युपगमे च इत्युक्ते आवरणाभ्युपगमे च जडविशिष्टमात्मानम् आवृणोति इति स्वीक्रियते चेत् किं भवति अभ्युपगमे च विशेषण अनावारक विशिष्ट आवारक शक्ति अभिभवस्य विशेष्य आवारक शक्ति अभिभवं विना अयोगेन विशिष्टम् आवृतं वर्तते किन्तु वस्तुस्थितिः का विशेषणस्य आवरणं नास्ति विशेष्यस्य आवरणं वर्तते तर्हि यावत्पर्यन्तं विशेष्यस्य आवरणं न निवर्तते तावत्पर्यन्तं विशिष्टस्य आवरणं निवृत्तमिति व्यवहर्तुं न शक्यते तदेव उच्यते सम्यक् श्रद्धया पङ्क्तिसमन्वयं कुर्वन्तु विशेषण अनावारक विशिष्ट आवारक शक्त्यभिभवस्य विशेष्य आवारक शक्त्यभिभवं विना अयोगेन विशिष्टस्य आवरणं निवृत्तमिति कदा वक्तुं शक्यते यदा विशेष्यस्य आवरणं निवर्तते तदा एव वक्तुं शक्यते तद्विना न शक्यते इत्याशयः विशिष्ट आवारक शक्त्यभिभवस्य विशेष्य आवारक शक्त्यभिभवं विना अयोगेन अस्तु एतावत् जातं शुक्त्याकारवृत्त्या किं कर्तव्यं विशेष्य आवरणं निवर्तनीयं तर्हि शुक्त्याकारवृत्त्यैव शुद्धात्मप्रकाशो भविष्यति तर्हि तदर्थं ब्रह्मसाक्षात्कारः किमर्थः शुक्त्याकारवृत्त्यैव शुद्धात्मप्रकाशापातात्
इति चेत् एतावत्पर्यन्तं पूर्वपक्षः। समाधानं किमिति पश्यन्तु। इति चेन्न अनवबोधात् वेदान्तिनां प्रक्रिया भवद्भिः सम्यक् न गृहीता अस्ति। अनवबोधप्रयुक्तः अयं प्रश्नो जातः अस्ति। किं पृष्टं तैः? अवच्छिन्नं चैतन्यम् अविद्याकल्पितम् इति उक्तम्। अवच्छिन्नं चैतन्यम् अज्ञानकल्पितं नास्ति। अवच्छेदकं केवलं कल्पितं वर्तते, अवच्छिन्नं न कल्पितम्। अवच्छिन्नं कल्पितमिति केवलं व्यवहारमात्रम्। किं कल्पितम्? अवच्छेदकः कल्पितः। उदाहरणम् अस्माकं तदेव। घटः अस्ति चेत् घटावच्छिन्नाकाशः इति व्यवह्रियते। अस्माभिः व्यवह्रियते तावता आकाशस्य किमपि न जायते। आकाशं तथैव घटः अवच्छेदं करोति। तर्हि घटस्य अवच्छेदकत्वम् अस्ति इति कृत्वा आकाशः अवच्छिन्नो जातः इति व्यवह्रियते। वस्तुतः आकाशस्य किमपि न जायते। अस्माकं भ्रमः अयम् आकाशः अवच्छिन्नो जातः इति। तद्वदेव कश्चित् उपाधिरस्ति चेत् उपाधिना चैतन्यम् अवच्छिद्यते इत्युक्ते चैतन्यं कल्पितमिति न आशयः। चैतन्यं तु पूर्वमेव वर्तते। तत्र अवच्छेदकं किञ्चित् कल्पितं वर्तते। अवच्छिन्नं न कल्पितम्, अवच्छेदकं कल्पितम् इति तत्र प्रक्रिया सम्यक् ज्ञातव्या। अतः सिद्धिकाराः वदन्ति अनवबोधप्रयुक्तः अयम् आक्षेपो वर्तते। तर्हि अवबोधार्थं स्वकीयं मतं विस्तरेण उच्यते आचार्यैः। इति चेन्न अनवबोधात् न हि अविद्याकल्पिते अवच्छिन्ने अस्माभिः अविद्या वा तच्छक्तिर्वा अभ्युपेयते। अविद्याकल्पितं यत् अवच्छिन्न चैतन्यं तत्र अविद्यावरणम् अथवा अविद्यायाः शक्तिः अस्माभिः स्वीक्रियते इति न। कुतः? चैतन्यमात्रे एव अस्माभिः अविद्यावरणं स्वीक्रियते। चैतन्ये तत्र अग्रे अत्रैव अस्ति श्लोकः। आश्रयत्व विषयत्व भागिनी निर्विभागचितिरेव केवला इति। निर्विभागचितिः इत्युक्ते जीवत्व ईश्वरत्व अनाक्रान्ता शुद्धचितिः। तत्रैव अविद्याश्रयत्वम् अविद्या विषयत्वम् अस्माभिः स्वीक्रियते। आवरणं तु शुद्धचैतन्ये एव, न तु अवच्छिन्न चैतन्ये इति। पश्यन्तु। न हि अविद्याकल्पिते अवच्छिन्ने अस्माभिः अविद्या वा तच्छक्तिर्वा अभ्युपेयते। अविद्याकल्पिते अवच्छिन्न चैतन्ये अस्माभिः अविद्या वा तच्छक्तिः वा न अभ्युपगम्यते। कुत्र तर्हि अभ्युपगम्यते? किन्तु चैतन्यमात्रे एव, शुद्ध चैतन्ये एव अविद्यावरणं वर्तते इत्याशयः। अस्तु, किन्तु तर्हि एतादृशः व्यवहारः कथम् आगतः इत्युक्ते व्यवहारं प्रति कारणं वदन्ति। तस्मिंस्तु शुद्ध चैतन्ये तु किं जातं? तस्मिंस्तु सर्वं जडम् अध्यस्तम् अस्ति। यस्मिन् चैतन्ये अविद्यावरणं वर्तते तस्मिन् चैतन्ये सर्वं जडं कल्पितम्। तर्हि इदानीम् अविद्या यत्र वर्तते तत्रैव जडं कल्पितं। तर्हि इदानीं किं जातं? द्वयोः अविद्या प्रपञ्चयोः समानाधिकरण्यं जातं। यस्मिन् चैतन्ये अविद्यावरणं वर्तते तस्मिन्नेव चैतन्ये सर्वं जडम् अध्यस्तं वर्तते। तर्हि इदानीं समानाधिकरण्यं जातं। समानाधिकरणयोः अवच्छेद्यावच्छेदकभावः इति नियमानुरोधेन अविद्यावच्छिन्नम् अविद्यावच्छिन्नः जडविशिष्टः आत्मा इति केवलं व्यवह्रियते। वस्तुतः अवच्छिन्ने आत्मनि अविद्यावरणं नास्ति। अनवच्छिन्ने चैतन्ये एव अविद्यावरणं वर्तते। किन्तु तस्मिन् सर्वं जडम् अध्यस्तम् अस्ति इति एकाश्रयाश्रितत्वसम्बन्धात्। एकाश्रयाश्रितत्वम् इत्युक्ते सामानाधिकरण्यम्। यस्मिन् अधिकरणे अविद्या वर्तते, अविद्या आश्रिता वर्तते, तस्मिन्नेव जडमध्यस्थं वर्तते। अतः द्वयोः समानाधिकरण्यम् आगतम् इति कृत्वा जडावच्छिन्नं चैतन्यम् आवृतमिति व्यपदेशः। व्यपदेशः तथा क्रियते। जडावच्छिन्नं चैतन्यम् आवृतम् इति व्यपदेशमात्रं वर्तते। पश्यन्तु, किमपि नास्ति। चैतन्यं पूर्वमेव आवृतं वर्तते। आवृतं चैतन्यमेव जडेन अवच्छिन्नं जातं। तर्हि जडावच्छिन्नं चैतन्यम् आवृतमिति अस्माभिः व्यवह्रियते। तथा च तात्पर्यं किम्? अवच्छेदकम् एव अध्यस्तं वर्तते, अवच्छिन्नं न अध्यस्तम् इति आशयः। पश्यन्तु। तस्मिंस्तु सर्वं जडम् अध्यस्तम् अस्ति इति एकाश्रयाश्रितत्वसम्बन्धात् जडावच्छिन्न चैतन्यम् आवृतम् इति व्यपदेशः। अस्तु, अग्रे का प्रक्रिया? घटाकारवृत्त्या तु तदधिष्ठान चैतन्याभिव्यक्तौ तदवच्छेदेनैव तन्निष्ठ आवरण अभिभवः। पश्यन्तु, घटाकारवृत्तिर्भवति चेत्
चैतन्यस्य सर्वांशेन आवरणं भज्यते इति न। चैतन्यं भग्नावरणकं भवति किन्तु घटावच्छेदेनैव आवरणभङ्गो भवति, न सर्वावच्छेदेन। तदेव उच्यते घटाकारवृत्त्या तु तदधिष्ठानचैतन्याभिव्यक्तौ तदवच्छेदेनैव तन्निष्ठ आवरण अभिभवो जायते। अतः शुद्धात्मप्रकाशो नास्ति। शुक्तिज्ञानेन तदवच्छेदेन एव शुक्त्यवच्छेदेनैव आवरणभङ्गो भवति, न तु सर्वावच्छेदेन। सर्वावच्छेदेन आवरणभङ्गः स्यात् चेत् शुद्धात्मप्रकाशः स्यात्, सद्यो मोक्षः स्यात् इति आपत्तिः कर्तुं शक्येत। किन्तु घटाकारवृत्त्या घटावच्छेदेनैव आवरणभङ्गः क्रियते। समग्रं चैतन्यं भग्नावरणकं भवति इति न। आवरणस्य भङ्गः किञ्चिदवच्छेदेनैव भवति, अतः शुद्धात्मप्रकाशो नास्ति। किञ्चिदवच्छेदेन आवरणभङ्गो भवति इति कथम् उपपादनीयमिति अहं पूर्वं यां पङ्क्तिम् उक्तवान् सा पङ्क्तिः तत्र बहूनि उदाहरणानि सन्ति। किञ्चिदवच्छेदेन आवरणभङ्गः कां प्रक्रियामादाय उपपादयितुं शक्यते इति अचिरादेव वयं पश्यामः। पश्यन्तु, घटाद्याकारवृत्त्या तु तदधिष्ठानचैतन्याभिव्यक्तौ तदवच्छेदेनैव तन्निष्ठ आवरण अभिभवो जायते इति न शुद्धात्मप्रकाशापत्तिः। तत्र प्राचीनानाम् आचार्याणां वचनं प्रमाणत्वेन उपन्यस्यते। तदुक्तं संक्षेपशारीरके। अयं वस्तुतः प्रसिद्धः श्लोकः वर्तते। सिद्धौ पूर्वमपि आगतः वर्तते, पश्चादपि बहुवारम् अयं श्लोकः तत्र प्रमाणत्वेन उच्यते एव। तदुक्तं संक्षेपशारीरके। आश्रयत्व विषयत्व भागिनी निर्विभागचितिरेव केवला पूर्वसिद्धतमसो हि पश्चिमो नाश्रयो भवति नापि गोचरः। अज्ञानं तु अनादि वर्तते। पूर्वसिद्धतमः इति यत्तमः पूर्वमेव सिद्धम् इत्युक्ते अनादिकालात् सिद्धं वर्तते। तस्य पश्चिमः अज्ञानप्रयुक्तं यज्जीवचैतन्यं तज्जीवचैतन्यम् आश्रयोऽपि न विषयोऽपि न। पूर्वसिद्धतमसो हि पश्चिमः, पश्चादागतः जीवः, आश्रयोऽपि न विषयोऽपि न। तर्हि अविद्याश्रयत्वं वा अविद्याविषयत्वं वा कुत्र? निर्विभागचिति एव। तदेव उक्तम्, आश्रयत्व विषयत्व भागिनी निर्विभागचितिरेव केवला पूर्वसिद्धतमसो हि पश्चिमो नाश्रयो भवति नापि गोचरः इति। इतोपि एकः समीचीनः श्लोकः अस्ति। बहुनिगद्य किमत्र वदाम्यहं शृणुत संग्रहमद्वय शासने। बहु निरूपणं कृत्वा किं प्रयोजनम्? अद्वैत सिद्धान्तस्य संग्रहम् एकेन वाक्येन वक्तुम् इच्छामि। बहु निगद्य, बहु उक्त्वा किमत्र वदाम्यहं, किमर्थं? तत्र प्रयोजनं नास्ति। बहु विस्तरेण निरूपणं कृत्वा किं साधनीयं मया? शृणुत संग्रहम् अद्वय शासने। अद्वय शासने संग्रहं शृणुत। अहं वदामि यूयं शृणुत। किम् इत्युक्ते द्वितीया पङ्क्तिः तत्र मतस्य संग्रहं करोति। सकलवाङ् मनसातिगता चितिः सकलवाङ् मनस व्यवहारभाक् इति। वस्तुतः चितिः कीदृशी? सकलवाङ् मनसातिगता इत्युक्ते यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति। वाग्विषयोऽपि न भवति, मनसः विषयोऽपि न भवति। सकलवाङ् इत्युक्ते कस्यापीन्द्रियस्य कस्यापि प्रमाणस्य विषयो न भवति इत्याशयः। सकलवाङ् मनसातिगता चितिः इति वस्तुस्थितिः। द्वितीयपङ्क्त्या किमुच्यते? सकलवाङ् मनस व्यवहारभाक्। यद्यपि सकलवाङ् मनसातिगता चितिः, तथापि आरोपेण किं क्रियते? सकलवाङ् मनसा मनस व्यवहारभाक् भवति। आरोपवशात् सर्वोपि व्यवहारश्चलति। वस्तुतः चितिः अतिगता, प्रमाणव्यापारस्य विषयो न, किन्तु आरोपेण तु व्यवहारभाक् भवति इति वेदान्तशास्त्रस्य सारः अस्मिन् श्लोके संगृहीतः वर्तते इति च। तस्मात् अविद्यायां सत्यामपि। तर्हि इदानीं अविद्या वर्तते, तत् मूलाज्ञानं वर्तते इति स्वीक्रियताम्। मूलाज्ञानं तु शुक्तिज्ञानेन न निवृत्तं। तथापि शुक्तेः प्रकाशः उपपादनीयः अस्ति। रजतस्य बाधो वा अबाधश्च उपपादनीयः अस्ति। तत् कथम् इत्युक्ते बहवः प्रक्रियाविशेषाः निरूपिताः। विस्तरस्तु सिद्धान्तलेशसङ्ग्रहस्य 4थे परिच्छेदे अस्ति अस्य सर्वस्यापि। इदानीं तु अहं संक्षेपेण वदामि किं किं विवक्षितमस्ति। तस्मात् अविद्यायां सत्यामपि शक्त्यभिभवाद्वा। मूलाज्ञानं वर्तते,
किन्तु मूलाज्ञानस्य नानाशक्तयः सन्ति। तर्हि शुक्तिज्ञानेन कस्याश्चित् शक्तेः अभिभवो भवति, किञ्चिदवच्छेदेन शक्त्यभिभवो भवति। अतः तादृशस्थले अतः तत्र शुद्धात्मप्रकाशः स्यादिति आपत्तिः न कर्तव्या। सर्वांशेन आवरणस्य भङ्गो न जातः, किञ्चिदवच्छेदेन शक्तेः अभिभवो जातः इति। शक्त्यभिभवाद्वा अथवा तूलाज्ञानमिति पृथक् स्वीकुर्वन्तु, तूलाज्ञानस्य नाशो भवति इति स्वीक्रियताम्। केवलं मूलाज्ञानम् एव एकम् अज्ञानं वर्तते चेत् तस्य अज्ञानस्य नानाशक्तयः सन्ति इति स्वीकृत्य यदा शुक्तिज्ञानं वर्तते तदानीं शुक्तिविषयक अज्ञानशक्तेः अभिभवमात्रं भवति। यदा तज्ज्ञानं निवर्तते तदानीं पुनरपि आवरणं कर्तुं तादृशी शक्तिः समर्था भवति इति शक्तेः अभिभवः इति एका प्रक्रिया। अपरा प्रक्रिया तूलाज्ञानमिति पृथक् किञ्चित् स्वीक्रियताम्। तर्हि किं भवति, तूलाज्ञानस्य नाशो भवति इति स्वीक्रियताम्। तर्हि तूलाज्ञानानि तु बहूनि सन्ति इति, यावन्ति ज्ञानानि तावन्ति अज्ञानानि इति तादृशस्थले स्वीकर्तव्यं भवति। तूलाज्ञाननाशः इति वा भवतु, अवस्थाविशेषप्रत्यवः इति। अवस्थाविशेषस्य किञ्चित् वृत्तिदशायाम् अवस्थाविशेषस्य प्रत्यवः भवति इति। किञ्चित् कालं विद्यमानमपि अज्ञानं तत् न निवर्तयति इति। तत्र किम् उदाहरणं, तन्न निवर्तयति इत्युक्ते तन्न आवृणोति इति। तत्काले वृत्तिदशायां विद्यमानमपि अज्ञानं शुक्त्यवच्छिन्नं चैतन्यं न आवृणोति इति स्वीक्रियताम्। अथवा किम्, एकदेशनाशाद्वा, मूलाज्ञानस्य अनेके देशाः सन्ति, एकदेशः नष्टः इति वा स्वीक्रियताम्। तत्र पदानि अन्यानि, कैश्चिदुच्यते तूलाज्ञानस्य नाशः इति, कैश्चिदुच्यते मूलाज्ञानस्य एकदेशः नश्यति। तत्र केवलं पदं भिन्नं। भीरुभटवद् अपसरणाद्वा इति। यदा प्रतिपक्षिणां सैनिकाः वेगेन आक्रमणं कुर्वन्ति तदानीं भीरवः ये सैनिकाः ते किञ्चित् कालं यावत् पलायन्ते, न नष्टाः, पलायनं कुर्वन्ति। तद्वद् वृत्तिदशायाम् अज्ञानं ततः पलायते, वृत्तिः नष्टा चेत् पुनः आगत्य आवरणं करोति इति। भीरुभटवत् पलायनम् अपसरणम् इत्युक्ते नाशो नास्ति, वृत्तिदशायाम् आवरणं न करोति, तदभावे करोति। तत्र उदाहरणं भीरुभटाः इति। यदा वेगेन प्रतिपक्षिणाम् आक्रमणं चलति तदानीम् इमे भीताः सन्तः अपसरन्ति। शत्रुः किञ्चित् पृष्ठतः आगतः पुनः अपि आगत्य आक्रमणं कर्तुं प्रयत्नं कुर्वन्ति इति आशयः। एते सर्वेपि दृष्टान्ताः विस्तरेण सिद्धान्तलेशसङ्ग्रहे उपपादिताः एव, तत्रैव चतुर्थे परिच्छेदे विस्तरेण द्रष्टव्याः। कटवत् संवेष्टनम् इति। इदानीं यदा ज्ञानरूपा वृत्तिः अस्ति तदानीम् अज्ञानस्य कटवत् फोल्डिङ्ग् इति। कटवत् संवेष्टनम् इत्युक्ते तत्र अज्ञानं किञ्चित् कालं यावत् संवेष्टितं भवति, पुनः वृत्तिः नष्टा चेत् पुनरपि तस्याः तत्र विस्तारः पुनरुद्घाटनं भविष्यति इति। कटवत् संवेष्टनाद्वा तर्हि एतावत्पर्यन्तं भिन्नाः प्रक्रियाः सूचिताः। तस्मात् अविद्यायां सत्यामपि शक्त्यभिभवाद्वा तूलाज्ञाननाशाद्वा अवस्थाविशेषप्रत्यवाद्वा एकदेशनाशाद्वा भीरुभटवदपसरणाद्वा कटवत् संवेष्टनाद्वा यां कामपि अन्यतमां प्रक्रियां स्वीकुर्वन्तु। किम् उपपादनीयम्? आवरणभङ्ग अनिर्मोक्ष बाधानाम् उपपत्तिः। एतत्त्रयम् उपपादनीयम्। आवरणस्य भङ्गो भवति तदवच्छेदेन इति उपपादनीयं। यां कां प्रक्रियां स्वीकृत्य उपपादयन्तु। अनिर्मोक्षः, सद्यो मोक्षः इति न, ब्रह्मसाक्षात्कारेण सर्वांशेन यदा आवरणस्य भङ्गो भवति तदानीमेव मोक्षो लभ्यते। इदानीं तु सद्यो मोक्षः न भवति इति एतद् उपपादनीयम्। किं रूप्यस्य बाधो भवति इत्यपि उपपादनीयम्। एतत् सर्वम् अन्यतमां प्रक्रियाम् आश्रित्य उपपादनीयमिति। तस्मात् अविद्यायां सत्यामपि शक्त्यभिभवाद्वा तूलाज्ञाननाशाद्वा अवस्थाविशेषप्रत्यवाद्वा एकदेशनाशाद्वा भीरुभटवदपसरणाद्वा कटवत् संवेष्टनाद्वा आवरणभङ्ग अनिर्मोक्षबाधानाम् उपपत्तिः। इदानीम् अग्रिमः प्रश्नः। तत् अवस्थाज्ञानम् इति उच्यते, तूलाज्ञानम् इति उच्यते।
तत् मूलाज्ञानात् भिन्नं वा अभिन्नं वा इति उभयथापि दोषं प्रदर्शयितुम् इच्छन्ति न्यायामृतकाराः। स एव अग्रिमः प्रश्नः। ननु अवस्था अस्माकं पुस्तके मुद्रणदोषः अस्ति, भवतां पुस्तके कथमस्ति इति पश्यन्तु। अवस्थाविशेषाणाम् इति भवेत्। अस्माकं पुस्तके अवस्थाशेषाणाम् इति किञ्चित् मुद्रितमस्ति, तथा सम्यक् नास्ति। ननु अवस्थाविशेषाणाम् अज्ञान अभिन्नत्वे एक अज्ञानपक्षक्षतिः, अज्ञानभिन्नत्वे च साक्षात् ज्ञानेन निवृत्तिः, भ्रमाद्युपादानत्वञ्च न स्यात्। पश्यन्तु, अवस्थाज्ञानम् इति यदुच्यते तत् मूलाज्ञानात् भिद्यते न वा इति एकः प्रश्नः। यदि भिद्यते तर्हि एकमेव अज्ञानं वर्तते इति कथं वक्तुं शक्यते? तूलाज्ञानानि अनेकानि सन्ति खलु, अनन्तानि तूलाज्ञानानि सन्ति, अनन्तानि अवस्थाज्ञानानि सन्ति। यदि तानि अज्ञानानि, क्षम्यतां यदि मया बहुवारं ज्ञानानि ज्ञानानि इति उक्तं तर्हि तत् अज्ञानानि इति मम विवक्षितमस्ति। प्रायः मध्ये द्विवारं मया ज्ञानानि इति उक्तं, ज्ञानानि इति न, अज्ञानानां विषये चर्चा। मूलाज्ञानापेक्षया अवस्थाज्ञानानि, अज्ञानानि इति अवस्थाज्ञानानि तूलाज्ञानानि यदि पृथक् सन्ति इति स्वीक्रियते तर्हि एकमेव अज्ञानं वर्तते इति कथम्? पक्षः क्षीयेत, सः पक्षः न स्वीकृतः इत्येव आशयः। तर्हि अभिन्नत्वं स्वीक्रियताम्, अभिन्नत्वमिति। ननु अवस्थाविशेषाणाम् अज्ञान अभिन्नत्वे एक अज्ञानपक्षक्षतिः। मया किञ्चित् अन्यथा उक्तं वा इति, किञ्चित् अन्यथा उक्तं भोः। अवस्थाविशेषाः तावदनेके सन्ति, ते यदि अज्ञान अभिन्नाः तर्हि नानाज्ञानपक्षः खलु भवति। पश्यन्तु, मया किञ्चित् अन्यथा उक्तं, कृपया श्रद्धया तत् परिष्कुर्वन्तु। अवस्थाविशेषाः यदि अनेके सन्ति ते च अज्ञान अभिन्नाः सन्ति तर्हि अनेकानि अज्ञानानि इत्येव तस्य अर्थः। अनेके अवस्थाविशेषाः मया स्वीक्रियन्ते, ते च अज्ञान अभिन्नाः सन्ति इत्युक्ते अनेकानि अज्ञानानि सन्ति इति मया स्वीकृतं। तर्हि एकाज्ञानपक्षक्षतिः भवति तस्मिन् पक्षे। अस्तु, अनेके अवस्थाविशेषाः सन्ति, ते च अज्ञानात् भिद्यन्ते इति पक्षः यदि स्वीक्रियते तर्हि कः दोषः? अज्ञानभिन्नत्वे च साक्षाज्ञानेन निवृत्तिः, भ्रमाद्युपादानत्वञ्च न स्यात्। पश्यन्तु, भ्रमोपादानत्वम् अज्ञानस्य लक्षणम् इति अस्माभिः स्वीकृतं। भ्रमोपादानत्वम् अज्ञानस्य लक्षणं, किन्तु अवस्थाविशेषाणां भ्रमोपादानत्वम् अस्ति वा इति किञ्चित् चिन्तनीयम्। अज्ञानभिन्नत्वे, अज्ञानापेक्षया अवस्थाविशेषाः भिन्नाः इति स्वीक्रियते चेत् भिन्नानां तेषाम् अवस्थाविशेषाणां भ्रमं प्रति उपादानत्वमेव न भवति। भ्रमं प्रति उपादानत्वमपि न भवति इत्येको दोषः। ज्ञानेन निवृत्तिरपि न भवति, यतोहि ज्ञानम् अज्ञानस्यैव खलु निवर्तकम्। एते अवस्थाविशेषाः तु अज्ञानात् भिद्यन्ते। सम्यक्, अज्ञानात् भिन्नाः यदि इमे अवस्थाविशेषाः तर्हि ते ज्ञानेन न निवृत्ताः भवन्ति। ज्ञानं तु अज्ञानस्यैव निवर्तकं खलु, एते तु अज्ञानात् भिन्नाः सन्ति, तर्हि तेषां निवृत्तिर्ज्ञानेन न स्यात् इति प्रथमो दोषः। अज्ञानभिन्नत्वे च साक्षात् ज्ञानेन निवृत्तिः न स्यात्। द्वितीयः कः दोषः? भ्रमाद्युपादानत्वञ्च न स्यात्, यतोहि भ्रम उपादानो अज्ञानस्य खलु लक्षणम्। एते तु अज्ञानभिन्नाः सन्ति, एते यदि अज्ञानभिन्नाः तर्हि तेषां भ्रमोपादानत्वं नास्ति। भ्रमोपादानत्वम् अज्ञानस्य लक्षणम्, अवस्थाविशेषाश्च अज्ञानात् भिन्नाः सन्ति तर्हि तेषां भ्रमोपादानत्वं न स्यात्, तेषां ज्ञानेन निवृत्तिर्न स्यात् इति। ननु अवस्थाविशेषाणाम् अज्ञान अभिन्नत्वे एकाज्ञानपक्षक्षतिः, अज्ञानभिन्नत्वे च साक्षात् ज्ञानेन निवृत्तिः, भ्रमाद्युपादानत्वञ्च न स्यात्। किञ्च इतोपि एकः दोषः।
तेषाम् इव शुक्तिरूप्यस्य एव उपादाननाशं विना नाशप्रसङ्गश्च इति अपरोऽपि दोषः अस्ति। पश्यन्तु, अवस्थाविशेषाः अज्ञानाद् भिन्नाः सन्ति, अनादयश्च सन्ति। इत्युक्ते तेषाम् उपादानकारणं किमपि नास्ति। तर्हि अवस्थाविशेषाणां नाशः उपादाननाशं विनापि भवति इति त्वया अवश्यं स्वीकर्तव्यं वर्तते। उपादानं यदि अस्ति, अवस्थाविशेषाणाम् उपादानं किञ्चिदस्ति चेत् उपादाननाशात् एतेषामपि नाशः इति वक्तुं शक्येत। किन्तु एते अनादयः सन्ति अवस्थाविशेषाः, तर्हि एतेषाम् उपादानं नास्ति इत्याशयः। तर्हि एतेषां नाशो भवति न वा इत्युक्ते नाशो भवति, किन्तु उपादाननाशं विनैव तेषां नाशो भवति इति त्वया अवश्यम् अङ्गीकर्तव्यम्। अस्तु, तेन किं? तर्हि रूप्यस्यापि तथैव अस्तु। रूप्यस्यापि उपादाननाशं विनैव नाशः भवतु। कुत्रचित् एकत्र भवता उपादाननाशं विनापि नाशः अङ्गीकर्तुं शक्यते चेत् तद्वद् रूप्यस्थले अपि उपादाननाशं विनैव रूप्यस्य नाशो भवतु इति तत्र आक्षेप्तुः अभिप्रायो वर्तते। पश्यन्तु, तेषाम् इव अवस्थाविशेषाणाम् इव अवस्थाविशेषाणां नाशो भवति इति तु स्वीक्रियते, किन्तु अवस्थाविशेषाणाम् अनादित्वं स्वीकृतम्। अनादित्वं स्वीकृतमिति कृत्वा तेषाम् उपादानं किमपि नास्ति, तर्हि तेषां नाशस्तु भवति, किन्तु उपादानं किमपि नास्ति। तर्हि उपादाननाशं विनैव तेषां नाशो भवति इति स्वीक्रियताम्। उपादाननाशं विनैव तेषां नाशो भवति इति एकत्र स्वीकर्तुं शक्यते चेत् रूप्यस्यापि उपादाननाशं विना विनाशं भवतु इति अहम् आपादयामि इति पूर्वपक्षिणाम् आशयः। तेषाम् इव रूप्यस्य एव उपादाननाशं विनापि नाशप्रसङ्गश्च। इतोपि एकः दोषः अस्ति, शुक्त्यज्ञानं नष्टम् इति अनुभवविरोधश्च। मम पूर्वं शुक्त्यज्ञानम् आसीत्, इदानीं शुक्त्यज्ञानं नष्टम् इति खलु वक्तव्यम्। किन्तु उपादाननाशं विनैव नाशो भवति चेत् शुक्त्यज्ञानं नष्टम् इति अनुभवः कथम् उपपादनीयः? शुक्त्यज्ञानं न नष्टम्, उपादाननाशं विनैव रूप्यस्य नाशः खलु। रूप्यस्य उपादानं किं? शुक्त्यज्ञानं। वस्तुतः किं वक्तव्यम्? उपादानं नष्टम्, अत एव उपादेयं नष्टम्। शुक्त्यज्ञानं नष्टम्, अत एव तदुपादानकं रूप्यं नष्टम् इति वक्तव्यम्। किन्तु पूर्वोक्तरीत्या उपादाननाशं विनैव रूप्यस्य नाशः उपपादयितुं शक्यते चेत् अयम् अनुभवः कथं समर्थनीयः? शुक्त्यज्ञानं नष्टम् इति अनुभवस्तु अस्ति, किन्तु तद्विरोधोऽपि भवति इति आशयः। पश्यन्तु, इदानीं मिलित्वा प्रश्नं तत्र पङ्क्तिं पठामि। ननु अवस्थाविशेषाणाम् अज्ञान अभिन्नत्वे एकाज्ञानपक्षक्षतिः अज्ञानभिन्नत्वे च साक्षात् ज्ञानेन निवृत्तिः, भ्रमाद्युपादानत्वं च न स्यात्, तेषाम् इव रूप्यस्यैव उपादाननाशं विना नाशप्रसङ्गश्च, शुक्त्यज्ञानं नष्टम् इति अनुभवविरोधश्च इति चेत् न। अवस्थानाम् अज्ञानात् भेदः स्वीक्रियते वा अभेदः स्वीक्रियते वा इति प्रश्नं कृत्वा उभयत्रापि दोषः न्यायामृतकारैः प्रदर्शितः अस्ति। अस्य प्रश्नस्य समाधानम् अग्रिमकक्षायाम्, इत्युक्ते सोमवासरे वयं तत्र समाधानं पठामः। यदि एतावत्पर्यन्तं पाठिते अंशे कोऽपि प्रश्नः अस्ति तर्हि अवश्यं प्रष्टुं शक्यते, अन्यथा मङ्गलं कुर्मः। अज्ञान भिन्नत्व पक्षे तस्य अनुपादानत्वं वयं कथं वदामः? अवस्था विशेषः अज्ञानात् भिद्यते। कश्चित् वस्तु भवेत्। हाँ, तदेव अज्ञानातिरिक्तं किञ्चित् वस्तु। इदानीं किं भवति? षडस्माकम् अनादयः इत्यत्र इदानीं सप्त अस्माकम् अनादयः इति स्यात्। इदानीम् सप्त इत्युक्ते अवस्थाविशेषास्तु अनेके सन्ति, किन्तु जात्येकवचनं स्वीकृत्य मया अस्तु सप्त अनादयः सन्ति। किं जातम्? तस्य अनादित्वं केन कारणेन स्वीकरणीयम्? इत्युक्ते अनादिकालात् इयं भ्रमपरम्परा तु अस्ति खलु। किन्तु शुक्ति अवच्छिन्न चैतन्यस्य अज्ञानं शुक्ति अज्ञानं अनादिकालात् अस्ति इति खलु वक्तव्यम्। अज्ञानस्य जन्यत्वे किं मानमस्ति?
अज्ञानस्य जन्यत्वे मानमेव नास्ति खलु। शुक्ति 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 यदि साधी शुक्ति एक साधी वस्तु है। अस्य प्रश्नस्य उत्तरम् अज्ञानलक्षणे प्रथमः अयमेव प्रश्नः खलु आसीत्। शुक्तेः सादित्वे अज्ञानस्य सादित्वम् इति निराकृतं खलु। तत्र प्रथमः प्रश्नः आचार्याः, अज्ञानलक्षणनिरुक्तिः इति प्रकरणम् अस्माभिः पठितं। तत्र प्रथमः अव्याप्तिदोषः अत्रैव सादिशुक्त्यवच्छिन्नचैतन्यावारके अज्ञाने अव्याप्तिः, तत्र समाधानम् उक्तम्। शुक्तेः केवलं सादित्वं वर्तते, अज्ञानम् अज्ञानस्य वा अवस्था विशेषस्य वा सादित्वं न आयाति इत्येव। किन्तु अत्र तु वयं शुक्ति अज्ञानस्य अज्ञानभिन्नत्वं शुक्ति अज्ञानम् अवस्था विशेषं किञ्चित् वस्तु अस्ति। एवं मूलाज्ञानात् भिद्यते, मूलाज्ञानात् भिद्यते, अज्ञान भिन्नं किञ्चित् वस्तु अस्ति तस्य अनादित्वम् अनुपादानत्वं केन कारणेन अस्माभिः पश्यन्तु। सादित्वे मानं वक्तव्यं। सादित्वे मानं नास्ति चेत् अनादित्वं स्वीकर्तव्यम् इति खलु शास्त्रमर्यादा। सादित्वे किञ्चित् मानम् अस्ति चेत् सादित्वं स्वीकर्तव्यम्, अन्यथा अनादित्वं स्वीकर्तव्यम्। इदानीं पूर्व अध्यासं प्रति उत्तरोत्तर अध्यासं प्रति पूर्व अध्यासः कारणम् इति नियमानुरोधेन प्रवाहतः अनादित्वं सर्वस्यापि अध्यासस्य अस्ति खलु। तर्हि तत् कारणीभूतस्य अस्य अवस्था विशेषस्यापि अनादित्वं स्वीकर्तव्यमेव। इदं शास्त्रीयभाषया धर्मिग्राहकमानेन इति पदं प्रयुज्यते। येन मानेन धर्मी गृह्यते तेनैव मानेन तस्य अनादित्वमपि सिद्ध्यति इति। अनादिकालाद् यदि भ्रमपरम्परा उपपादनीया तर्हि कारणीभूतस्य अवस्था विशेषस्य अनादित्वं विना सा परम्परा न उपपद्यते, अनादिपरम्परा। तर्हि धर्मिग्राहकमानेन सिद्ध्यत् इदम् अवस्था विशेषरूपम् अज्ञानम् अनादित्वेनैव सिद्ध्यति इति। एवं तर्हि इदानीम् अस्माभिः अद्य प्रश्नः पठितः अस्ति। प्रश्नं स्मरन्तु। अग्रिमकक्षायाम् अहं किञ्चित् संक्षेपेण पुनरपि प्रश्नस्य अनुवादं कृत्वैव उत्तरं पठामि। अस्तु, अधुना समापयामः। अस्तु आचार्य। मायाकल्पितमात्रता मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।